ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवभूतो महिषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदरे नमः यादयिषु शिवतमा शिवम् बभूवते धनुः शिवासरव्याया तवतया नो रुद्रमृळय याते रुद्रशिवा तनोरघोरापापकासिनी मया नस्तनुवाचन्तमया गिरिशन्ताभिषाकसे यामिषुम् गिरिशन्तहस्ते विभर्षस्तवे शिवाङ्गिरित्रताम् गुरुमाहि पुंसे पुरुषम् जगतो शिवेन वचसा त्वा गिरिसाक्षावदामसि यथा नः सर्वमिज्जगत यक्ष्मगुम् सुमना असदो अध्यवोचदधिभक्ता प्रथमो दैव्याभिषको अहीकुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असव्यस्ताम्रो अरुणभृतभद्रुः सुमङ्गलः ते चेमागुम् रुद्रा अभितो दिक्षो सीता सहस्रसो वैशागुम्भेण ईमहे असव्यावसर्पति नीलग्रे भाविलोहितः उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः उतैनम् विश्वा भूतानि सदृष्टा मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन् नमः प्रमुञ्च धन्वनस्त्वमभयो रात्र्योर्ज्याम् याश्च ते हस्तैषवः पराता भगवो वप अवतत्य धनुस्त्वगुम् सहस्राक्षस्य ते शुधे निशीर्य शल्यानाम् मुखा शिवो नः सुमना भव विद्यम् धनुः कपर्दिनो विशल्यो बाणवागुम् भूता अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभूय नमस्ते अस्त्वायुधाय नाददाय दुष्णवे उभाभ्यामुतते नमो बाहुभ्याम् तव धन्वने परिधे धन्वनो हेतिरस्मान् नृणक्तो विश्वतः अथो य इषु निस्तवारे अस्मन्निधे हितम् नमस्ते।